ओम नमो भगवते रुद्राय ओम नम नमस्ते रुद्रमन्यवभूतोतयिषभे नमः नमस्ते अस्तु धन्वने बाहुभ्यामुतते नमः यातयिषु शिवतमा शिवं बभूवते धनुः शिवासरव्या यातवतया नो रुद्रमृणया या ते रुद्र शिवातनोरखोरापापकासिने तया नस्तनुवाशन्तमया गिरिशन्ताभिचाकसेः यामिषुम् गिरिशन्तहस्ते बिभर्षस्तवे शिवाङ्गिरिप्रताम् कुरुमाहि पुंसे पुरुषम् जगत् शिवेन वचसा त्वा गिरिशाच्छावदामसि यथा नः सर्वमिज्जगत यक्ष्मगुं सुमना असद अध्यवोचदरि भक्ता प्रथमो दैव्याभिषको अहि गुश्च सर्वान् जम्भयन् सर्वाश्च यातु धान्यः असव्यस्ताम्रो अरुणभूत बभ्रुः सुमङ्गलः ते चेमागुं रुद्रा अभितो दिक्षो सीता सहस्रसो वै शागुम्भेणैमहे असव्यावसर्पति नीलग्रे भाविलोहितः उतैनं गोपा अदृशन्नदृशन्नुदहार्यः उतैनं विश्वाभूतानि सदृष्टा मृडयातिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मेढुषे अथो ये अस्य सत्त्वानो हन्तेभ्यो करन् नमः प्रमुञ्च धन्वनस्त्वमभयो रात्र्यार्ज्याम् याश्च ते हस्तैषवः पराता भगवो वप अवतत्य धनुस्त्वगुं सहस्राक्षस्य ते शुधे निशीर्य शल्यानां मुखा शिवो नः सुमना भव विद्यन् धनुः कपर्दिनोऽपि शल्यो बाणवागुं भृता अनेशन्नस्येषव आभुरस्य निषङ्गदिः या ते हेतिर्मेढुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभूय नमस्ते अस्त्वायुधाय नाततय दुष्टवे उभाभ्यामुत